संसदः शीतकालिकस्य सत्रस्य चतुर्थं दिनम् अद्य लोकसभायां ध्वनिमतेन अभ्युपगतं जम्मूकश्मीरेण सम्बद्धं विधेयकद्वयम् अद्य राज्यसभायाम् अभ्युपगमनार्थमस्ति सूचिबद्धम्। अथ लोकसभायाम् अद्य एषमः केन्द्रीय विश्वविद्यालय संशोधन विधेयके भवेत् चर्चार्थम्। तेलंगाना राज्ये कांग्रेस दलीय नेतुः रेवंत रेड्डी इत्यस्य स्यात् अद्य मुख्यमन्त्रिरूपेण शपथकार्यक्रमः। हैदराबाद नगरे आयोज्यमाने शपथग्रहण समारोहे भवेयुः अनेके शीर्षस्तरीयाः जनाः नेतारः च उपस्थिताः। रक्षामंत्री राजनाथ सिंहः तमिलनाडु राज्ये चक्रवातात् मिग्जॉम इत्यतः दुष्प्रभावितेषु क्षेत्रेषु अद्य कुर्यात् वायवीयं सर्वेक्षणम्। तमिलनाडु राज्यस्य मुख्यमन्त्रिणं सम्मिल्य साहाय्योद्धारकार्याणि आलक्ष्य भवेत् तदीयं समीक्षोपवेशनम्। संयुक्त राष्ट्र महासचिवः गाजा क्षेत्रे पूर्णतः युद्धविरामार्थं विहितवान् आह्वानं। सुरक्षा परिषदम् आलक्ष्य कार्यजातं सम्पादयितुम् अथ विनाशम् अवरोद्धुं तत्पक्षतः कृता अध्यर्थना। तावत् गाजा क्षेत्रे साम्प्रतं यावत् मृतकानां संख्या 16,000तः अपि जाता अधिका। अथ क्रीडावार्तासु कनिष्ठवर्गीयायाः पुरुष हॉकी क्रीडायाः विश्वचषक प्रतियोगितायाम् अद्य भारतीयदलस्य सामुख्यं स्पेन् दलविरुद्धं प्रथमे हि संघट्टे तावत् दक्षिणकोरियादलं पराजित्य साम्प्रतं विजयशृङ्खलाम् उपपादयितुं सन्ततं तत्परं स्यात् भारतम्। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। लोकसभायाम् ऐषमः अनुदानानुपूरकाध्यर्थनापरम् अथ सत्रद्वयपूर्वार्थम् अतिरिक्तानुदानाध्यर्थनापरं च प्रकरणं चर्चायाः अनन्तरम् अभ्युपगतं कर्तुं सदने उपस्थाप्येत। एतदतिरिच्य लोकसभायाम् ऐषमः केन्द्रीय विश्वविद्यालय संशोधन विधेयकम् अपि चर्चायाः अनन्तरं पारितं भवेत्। तत्रैव राज्यसभायां देशस्य आर्थिकस्थितिविषयिणी अल्पकालिकी चर्चा अपि अद्य प्रवर्तेत। सहैव जम्मूकश्मीरारक्षण संशोधन विधेयकम् अथ च जम्मूकश्मीर पुनर्घटन संशोधन विधेयकमपि चर्चायाः अनन्तरं राज्यसभायाम् अभ्युपगतं भवेताम्। अवधातव्यमस्ति यत् लोकसभायां विधेयकद्वयं बुधवासरे एव पारितं गतं। तत्रैव विधिमन्त्री अर्जुनराम मेघवालः ऐषमः निरसन संशोधन विधेयकं चर्चायाः अनन्तरं पारितं कर्तुं सदने स्थापयेत्। विधानसभा निर्वाचनानन्तरं पञ्चराज्येषु प्रशासनविरचनार्थं प्रक्रिया तावत् तीव्रीभूता अस्ति। मिजोरम राज्ये विधानसभा निर्वाचने जयं प्राप्तः जोरम पीपुल्स मूवमेंट इत्यस्य दलस्य नेता लाल दुहोमा इत्यसौ गतदिने प्रशासनारोहणार्थं प्रस्तावं समुपस्थापितवान्। लाल दुहोमा इत्यसौ राजभवने मिजोरम राज्यस्य राज्यपालं डॉक्टर हरि बाबू कंभम पतिं मिलितवान्। अवधेयास्पदम् एतत् यत् जोरम पीपुल्स मूवमेंट इति दलपक्षतः लाल दुहोमाः मुख्यमन्त्रिपदाय प्रत्याशित्वेन अस्ति। येन उक्तं यत् राज्यपालं सम्मिल्य नवप्रशासनस्य रचना विषयिणी चर्चा तत्र जाता इति। जम्मूकश्मीरेण सम्बद्धे ऐषमः जम्मूकश्मीरारक्षण संशोधन विधेयकं जम्मूकश्मीर पुनर्घटन संशोधन विधेयकं च गतदिने लोकसभया अभिस्वीकृते। एतत् विधेयकद्वयम् अधिकृत्य केन्द्रीय गृहमन्त्री अमित शाहः सदने सविस्तरं प्रत्युत्तरितवान्। सः उक्तवान् यत् राज्ये गतेभ्यः 70 वर्षेभ्यः अपमानितेभ्यः जनेभ्यः एतत् विधेयकं न्यायं प्रापयिष्यति इति। सः उक्तवान् यत् प्रशासनं विधेयकमाध्यमेन विस्थापितानां दुःखं कथञ्चित् न्यूनं कृतवत् इति। जब ये विस्थापित हुए तब देश के अन्य हिस्सों में अपने ही देश में शरणार्थी बनकर उनको जाना पड़ा। दिल्ली, बेंगलुरु, पुणे, अहमदाबाद, चेन्नई, न जाने कहां कहां गए। लगभग वर्तमान के आंकड़ों के अनुसार 46,631 परिवार और 1,57,967 लोग
अपने ही देश में विस्थापित हो गए और इस तरह से विस्थापित हुए कि उनकी जड़ें ही अपने खुद के देश से, अपने खुद के प्रदेश से, अपने खुद के वतन से उखड़ कर रह गई। ये बिल उनको अधिकार देने का है, ये बिल उनको प्रतिनिधित्व देने का है। लोकसभायां स्वीय सम्बोधनक्रमे गृहमन्त्री अमित शाहः एतदपि उक्तवान् यत् जम्मूकश्मीरसम्बद्धे विधेयकद्वये प्रस्तावः समक्षमागतः यत् एकां महिलां समेत्य कश्मीरतः विस्थापितसमुदायस्य सदस्यद्वयं विधानसभायां स्थानं प्राप्नुयात् इति। एतदतिरिच्य एकमासनं पाकिस्तानाधिकृतकश्मीरतः विस्थापितजनेभ्यः अपि आरक्षितं करिष्यते। तेलंगाना राज्ये कांग्रेस दलीय नेतुः रेवंत रेड्डी इत्यस्य मुख्यमन्त्रीरूपेण शपथकार्यक्रमः अद्य अनुष्ठितः भवेत्। हैदराबादनगरे आयोज्यमाने शपथग्रहणसमारोहे तावत् अनेके शीर्षस्तरीयाः जनाः नेतारः च उपस्थिताः भवेयुः इति आकल्यते। रक्षामंत्री राजनाथ सिंह तमिलनाडुराज्ये चक्रवातात् मिग्जॉम इत्यतः दुष्प्रभावितेषु क्षेत्रेषु अद्य वायवीयं सर्वेक्षणकार्यं कुर्यात्। तमिलनाडुराज्यस्य मुख्यमन्त्रिणं सम्मिल्य साहाय्योद्धारकार्याणि आलक्ष्य तदीयं समीक्षोपवेशनमपि तत्र भवेत्। मिग्जॉम इत्याख्यः चक्रवातः भारतस्य दक्षिणवर्तिराज्येषु विध्वंसकरूपं प्रदर्श्य साम्प्रतं दुर्बलायमानं प्रतिभाति। परम् एतेन चक्रवातेन तावत् सर्वतः दुष्प्रभावितं चेन्नईनगरं जातम्। तावत् राष्ट्रियापत् प्रतिकारबलेन राज्यापत् प्रतिकारबलेन च संयुज्य जलाप्लावितेभ्यः क्षेत्रेभ्यः जनान् निष्कासयितुं निरन्तरं श्रमः क्रियमाणः अस्ति। भारतीया वायुसेना अपि एतेन चक्रवातेन दुष्प्रभावितेषु क्षेत्रेषु सर्वविधं साहाय्यं समुद्धारकार्यं च समुपपाद्यते। ताम्बरम् इत्याख्यस्य वायुसैन्यस्थानकस्य चतुःसङ्ख्याकैः उदग्रयानैः तावत् चेन्नईनगरस्य उत्तरदक्षिणवर्तिषु 16 क्षेत्रेषु साहाय्यसमुद्धारपराणि कृत्यानि सम्पादितानि अथ भोजनसामग्र्यादीनां वितरणं च समुपकल्पितम्। वस्तुतः भारतीय वायुसैन्येन अधुना यावत् 1000 किलोग्रामतः अपि अधिकभारान्वितं साहाय्यसामग्रीजातं वितरितम् अस्ति। प्रधानमंत्री नरेंद्र मोदी मिग्जॉम इत्याख्यात् चक्रवातात् दुष्प्रभावितान् जनान् प्रति समवेदनाम् अभिव्यक्तवान् अस्ति। सामाजिकान्तर्जालपटले एक्स इत्यत्र प्रधानमंत्री सभावं सन्दिष्टवान् यत् मम समवेदनाः तावत् तैः कुटुम्बिजनैः सह सन्ति ये मिग्जॉम इत्याख्येन चक्रवातेन स्वकीयप्रियजनानां हानिम् ऊढवन्तः। विशेषतः तमिलनाडु, आन्ध्रप्रदेश, पुडुचेरी इत्येतेषु क्षेत्रेषु। मम प्रार्थनाः सन्ततमेव चक्रवातेन एतेन व्रणितैः दुष्प्रभावितैः च सर्वैः जनैः सह युगपदेव सन्ति। सम्बद्धाः अधिकारिणः दुष्प्रभावितानां जनानां सहायतार्थं निरन्तरं श्रमं कुर्वन्तः सन्ति अथ च सामान्यस्थितेः समुपपादनं यावत् ते स्वकर्म अनुष्ठास्यन्ति। अत्रान्तरे विभिन्नेषु राज्येषु विधानसभा निर्वाचनसङ्गरे जिताः भारतीय जनता पार्टी इति दलस्य सांसदाः गतदिने संसदः सदस्यतां समापयितुं त्यागपत्रम् अभ्यर्पितवन्तः। त्यागपत्रप्रदानार्थं गतानां सांसदानां प्रतिनिधित्वं भाजपादलाध्यक्षः जेपी नड्डा कृतवान्। सांसदाः लोकसभाध्यक्षम् ओम बिरला वर्यं संसद्भवनपरिसरे एव सम्मिलितवन्तः। ध्येयास्पदमस्ति यत् साम्प्रतं यावत् आहत्य 10 संख्याकाः सांसदाः त्यागपत्रम् अभ्यर्पितवन्तः सन्ति। डीएमके इत्येतस्य दलस्य सांसदस्य सेन्थिलकुमारस्य विवादास्पदं कथनं संसदि बहिः च अभिगुञ्जितम् आसीत्। परं डीएमके दलस्य सांसदः विवादानन्तरं स्वीयाय आपत्तिजनकाय कथनाय साम्प्रतं खेदं प्रकटयन् सदने क्षमां याचितवान्। The statement made by me yesterday inadvertently, if it had hurt the sentiments of the members and sections of the people, I would like to withdraw it. And I request the words to be expunged from the and regret. Thank you. कांग्रेस दल पक्षतः अन्य विपक्ष दलेभ्यः च मुहुर्मुहुः प्रकाशितानि एतादृशानि विवादास्पद वक्तव्यानि आलक्ष्य
भाजपादलम् आक्रामकं जातमस्ति। केन्द्रीयमन्त्री अथ भाजपादलस्य नेता राजीवचन्द्रशेखरः कांग्रेसदलं समेत्य विपक्षिदलानि आलक्ष्य अनुचितराजनीतेः आरोपपरं वक्तव्यं स्वकीयं प्रकाशितवान्। सः उक्तवान् यत् भाजपादलं देशः च एतादृशीं राजनीतिं सुदृढमनसा सम्मुखीकरिष्यतः। अपरत्र डीएमके इत्येतस्य दलस्य सांसदस्य सेन्थिलकुमारस्य अथ तेलङ्गानाराज्यस्य कांग्रेसदलीयाध्यक्षस्य रेवन्त रेड्डी इत्यस्य च विवादपरां टिप्पणीम् आलक्ष्य केन्द्रीयमन्त्री अनुरागसिंहठाकुरः उक्तवान् यत् भारतस्य संस्कृतिं विरुध्य षड्यन्त्रम् उपपाद्यमानमस्ति इति। यदि आरम्भः राहुलगान्धेः स्वसंसत्क्षेत्रेण अमेठी इत्येतेन सम्बद्धात् पराजयात् परमेव जातः आसीत्। भारत की संस्कृति, भारत की अस्मिता, भारत की पहचान को मिटाने का एक सुनियोजित षड्यंत्र रचा जा रहा है और ये सुनियोजित सुविचारित योजना का एक हिस्सा है। अगर आप देखेंगे इसकी शुरुआत अमेठी की हार से ही हो गई थी और श्रीमान राहुल गांधी जी की अमेठी की हार के बाद उनका वो बयान जब दक्षिण भारत में जाकर वायनाड से उन्होंने दिया और नीचा दिखाने का काम उत्तर भारतीयों को करने का, उनके शब्द वो याद करवाते हैं कि कितनी घृणा भरी होगी और कैसे देश को अलग अलग टुकड़ों में देखने की उनकी सोच होगी। जगति प्रसिद्धं गुजरातस्य गरबा नृत्यं महनीयया उपलब्ध्या अस्ति संयुतम्। यतः गुजरातस्य गरबा इति नृत्यं यूनेस्को संस्थायाः अमूर्त सांस्कृतिकरिक्थसूच्यां साम्प्रतं समाविष्टं जातमस्ति। केन्द्रीयमन्त्री जी किशन रेड्डी सामाजिकसञ्चारपटले एक्स इत्यत्र एकं दृश्यश्रव्यसन्देशं प्रकाशयन् प्रसन्नतां प्रकटितवान्। सः लिखितवान् यत् एषा उपलब्धिः प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वयुतस्य प्रशासनस्य महतां प्रयासानां प्रमाणभूता अस्ति। अस्माकं समृद्धसंस्कृतिः, परम्पराः अथ रिक्थं च जगतः समक्षं प्रदर्शितानि जातानि इति। कनिष्ठवर्गीयायाः पुरुष हॉकी क्रीडायाः विश्वचषक प्रतियोगितायाः अद्य क्रमे भारतीयदलस्य सामुख्यं स्पेनदलविरुद्धं भवेत्। प्रथमे हि संघट्टे दक्षिणकोरियादलं पराजित्य भारतीयं दलं साम्प्रतं विजयशृङ्खलां स्वकीयां सन्ततम् उपपादयितुम् अद्य तत्परम् आलक्ष्येत। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।